अथ अष्टाध्यायी रुद्रे तृतीयोऽध्यायः। हरिः ओम्। आशुषिशानो वृषभो न भीमो गणागणः क्षोपणशर्खणीनां संक्रदनो निमिष एकवीरः शतगुंसेना अजयत्साकमिन्द्रः। संक्रदनेना निमिखेण जिष्णुना युत्कारेण दुःशवनेन द्रुक्णुना तदिन्द्रेण जयतत् सहध्वं युधो नर इकुहस्तेन वृक्ष्णा स इकुहस्तेः स निखङ्गभिर्वशी सगुंसष्टा सयूद इन्द्रो गणेन सगुंसुष्टजित् सोमपा बाहुशर्दुग्रदन्वा प्रतिहिता भिरस्ता बृहस्पते परिदीया रथेनो रक्षोहा मित्राम् अपबाधमानः प्रभञ्जन सेनाः प्रमुणो युधा जन् अस्माकमेद्यविता रथानां बलविज्ञाय स्थविरः प्रविरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जयत्रविन्द्र रथमातिष्ठ गोवित गोत्रविदं गोविन्दं वज्रबाहुं जनन्तमज्म प्रमुणन्तमोजसा इमगुं सजाता अनुविरद्वमिन्द्रः सखायो अनुसगुरबुद्वम् अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुश्चवनः पूतना खाडयुध्यो अस्माकगुंसेना अवतु प्रयत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानाम् अभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंषर्ध उग्रम् महामनसां भुवनश्चवानां गोखो देवानां जयतामुदस्तात् उद्दर्शय मघवन्नायुधान् युत्सत्वनां मामकानां मनागुंसि उद्वृत्रहन् वाजिनां युधरथानां जयतां यन्तु गोखाः अस्माकमिन्द्रः समृतेखु ध्वजेखु अस्माकं या इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्माम् उदेवा हवता हवेखु अमीखां चित्तं प्रतिलोभयन्ति गृहाणान् गान्यवे परेहि अभिप्रेहि निद्रुह वृत्सो शोके रन्देना मित्रास्तमसा सञ्चताम् अवसृष्टा परापतशरव्ये ब्रह्मसगुंषिते गच्छामित्रां प्रबद्य स्वमामिकां कञ्चनोच्छिषः रेता जयता नर इन्द्रो वः शर्म यच्छतु उग्रावः सन्तु बाहवो नागृह्या यथा सथ असो या सेना मरुतः परेखाम् अभ्येति न ओजसा स्पर्धमाना तां गुहुत तमसा पवृतेन यथा मे अन्यो अन्य न जानन् यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्नो इन्द्रो बृहस्पतिरदिति शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि ते वर्मणाश्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् पुरोर्वरीयो अरुणस्ते कृणोतु जयन्तन्वानुदेवा मदन्तु इति अष्टाध्यायी रुद्रे तृतीयोऽध्यायः।